स्क्रीन शेयरिंग मम अबद्धवशात् स्क्रीन शेयरिंग पेज निमेश पेज नंबर कियत् अस्ति 44 अस्ति खलु तर्हि अस्तु इदानीं वयम् आरम्भं कुर्मः. तर्हि एवं षड् अवयवानां विषये शास्त्रशरीरस्य षड् अवयवानां विषये प्रतिपादनम् अभवत्. इदानीं प्रयोजनम् अस्ति द्वयं, तस्मिन् विषये अस्माभिः इदानीं चर्चा करणीया अस्ति. तदस्ति प्रयोजनद्वयं नाम धर्मे च प्रत्यये चाङ्गम् इति. अर्थात् साध्वसाधुषु तत्र इदानीम् एकवारं वयं तस्य अन्वयक्रमं पश्यामः. तत्र अन्वयक्रमं पश्यामः साध्वसाधुषु शब्देषु ये अन्वाखेयाः ये प्रतिपादकाः शब्दाः सन्ति, ये अबोद्धारपदार्थाः स्थितलक्षणाः च अर्थाः सन्ति, ये कार्यकारणभावेन योग्यभावेन च स्थिताः सम्बन्धाः सन्ति इति एतावत्पर्यन्तम् अभवत्. कार्यकारणभावेन योग्यभावेन च स्थिताः सम्बन्धाः सन्ति. अनन्तरं ये धर्मे प्रत्यये च अङ्गं भवन्ति इति प्रयोजनं. ये नाम ये शब्दाः, ये अर्थाः. अनन्तरं किमस्ति, अनन्तरं ये च धर्मे च प्रत्यये च अङ्गं भवन्ति. अर्थात् यत्किञ्चित् धर्मस्य कृते अनन्तरं प्रत्यये च किं भवति, अङ्गं भवन्ति. अङ्गं नाम सहायकम् इत्यर्थः. सहायकं भवति ये इत्युक्ते ये नियमाः. अर्थात् अत्र ये नियमाः अर्थात् अथवा यत्किमपि अस्ति तद्धर्म, तत्र किमस्ति धर्मे च प्रत्यये च इति. धर्मे इत्युक्ते तस्य एवम् अर्थः स्वीकरणीयः, धर्मस्य अवबोधनाय इत्यर्थः. धर्मावबोधनाय इत्यर्थः. धर्मे नाम धर्मावबोधनाय. तत् किं भवति, धर्मोत्पत्तौ इत्यर्थः. धर्मे इत्युक्ते धर्मोत्पत्तौ इति. धर्मोत्पत्तौ नाम किमस्ति, तदपि अस्माभिः किञ्चित् चिन्तनीयमस्ति. धर्मोत्पत्तौ नाम किं भवति, अर्थात् शास्त्रे प्रतिपादित शास्त्रपूर्वक ज्ञानपूर्वक शब्द प्रयोगेण किं भवति, तत्र धर्मः भवति इति अस्ति. तत्र कथं धर्मः इति, धर्मः नाम मोक्षसहायकं भवति इत्यर्थः. धर्मे इति धर्मोत्पत्तौ अङ्गं भवति. धर्मोत्पत्तौ नाम मोक्षकारणं भवति इत्यर्थः. तर्हि तद् कथं भवति, तद् धर्मोत्पत्तौ कारणम् इत्युक्ते, तद् वयं जानीमः, पूर्वमेव वयं दृष्टवन्तः धर्मोत्पत्तौ कथं भवति इति. तत्र व्याकरणशास्त्रे पूर्वमेव प्रतिपादितवन्तः वयं, यदा साधुशब्दज्ञानेन किं भवति इति, साधुशब्दज्ञानेन साधुशब्दज्ञानं मोक्षकारकं भवति, मोक्षसाधनं भवति इति वयं पूर्वमेव वयं जानीमः. तर्हि तत्र यदा उदाहरणं वदामि, सम्यक् ज्ञातः, सुप्रयुक्तः इत्यादि वाक्यं भवन्तः जानन्ति. सम्यक् ज्ञातः, सुष्ठु प्रयुक्तः, एकः शब्दः सम्यक् ज्ञातः, सुष्ठु प्रयुक्तः, स्वर्गे लोके च कामधुक् भवति इति अस्माभिः उक्तमस्ति. पूर्वमेव महाभाष्यकारेण तत् प्रतिपादितमस्ति. एकः शब्दः सम्यक् ज्ञातः, सुष्ठु प्रयुक्तः, स्वर्गे लोके च कामधुक् भवति
इति आचार्येण पूर्वमेव उक्तमस्ति। तर्हि तत् धर्मः धर्म धर्मोत्पत्तौ तत् कारणं भवति तद् एकमस्ति। अर्थात् भवान् एकस्यैव शब्दस्य सम्यक् प्रयोगं करोति चेत् अर्थावगमनं सहितं तस्य सम्यक् प्रयोगं करोति चेत् तद् कामधेनु इव कामधु भवति। कुत्र? स्वर्गे लोके च उभयत्रापि, केवलं लोके इति न उभयत्रापि तद् कामधुक् भवति इति तत्र वदति। एवं तत्र किमस्ति, पूर्वमपि अस्माभिः एतदपि उक्तम्, अर्थात् किं धर्मे तत्र तत्र च ज्ञानपूर्वकप्रयोगः भवति तेन तेन धर्मनियमः इति महाभाष्येपि वयं पस्पशान्निके पठितवन्तः। शास्त्रपूर्वक ज्ञानपूर्वकप्रयोगेण इति शास्त्रे शास्त्रपूर्वकप्रयोगेण धर्मनियमः क्रियते इति अस्माभिः महाभाष्यस्य वाक्यं स्मरतु। महाभाष्यस्य तद् वाक्यं तत्र स्मरणीयमस्ति अस्माभिः। किं तत्र किमस्ति तत्र धर्मनियमः, धर्मनियमः उक्तः अस्ति, ज्ञाने उत प्रयोगे धर्मः इति प्रश्नः। ज्ञाने उत प्रयोगे धर्मः इति महाभाष्ये चर्चा अस्ति। तर्हि किम् उक्तं? ज्ञानपूर्वकप्रयोगे धर्मनियमः इति। अर्थात् ज्ञानपूर्वकप्रयोगः करणीयः। प्रयोगः कोऽपि वा कर्तुं शक्नोति, साधुशब्दानां वा भवतु असाधुशब्दानां वा भवतु, अर्थावगमने तु गतिः समाना एव भवति। तद् अग्रिमकारिकायाम् इतोपि अहं तत्र स्पष्टं करिष्यामि। अर्थात् साधुशब्दज्ञाने साधुशब्दप्रयोगे वा भवतु असाधुशब्दप्रयोगे वा भवतु, वयं किं तत्र अर्थावगमनं तु भवत्येव भो, तत्र तथा न भवति। यदा यदा वयं शास्त्रे वदामः गौः इति वदति, तत्र गावी गोणी गोपातलिका इति बहवः अपभ्रंशाः अपि सन्ति। अपभ्रंशानां प्रयोगेण अर्थावबोधः तु भवत्येव। यदा अस्माकं गृहे कोऽपि वा भवति, तस्य किमपि उच्चारणवैकल्यम् अस्ति इति चिन्तयतु, उच्चारणवैकल्यमस्ति, सः उच्चारणं करोति चेत् किं भवति, भवन्तः तोतला तोतला इत्यादि शब्दस्य प्रयोगं करोति। यदा यदा सः उच्चारणं करोति चेत् केषाञ्चन शब्दानां वर्णानाम् उच्चारणं सम्यक् न भवति, तदापि अस्माकं नित्यानुभवेन सः किं वक्तुम् इच्छति इति वयम् अवगन्तुं शक्नुमः बहुधाभ्यासेन। तर्हि सः साधुशब्दमेव प्रयोगं करोति, साधुशब्दस्यैव प्रयोगं करोति। तर्हि तत्र किं भवति, अनुभवेन अर्थावगमनं भवति, परन्तु तत्र धर्मः न भवति, तत्र धर्मः न भवति। धर्मः तु साधुशब्दस्य प्रयोगे एव भवति, तेन कारणेन धर्मोत्पत्तौ सहायकं भवति एतं व्याकरणशास्त्रम् इति एकं प्रयोजनम्। तत्र एकं प्रयोजनमस्ति धर्मे अङ्गम्, अङ्गं नाम मया पूर्वमुक्तं प्रयोजकम् इत्यर्थः। धर्मे अङ्गम्, धर्मे अङ्गम् इत्युक्ते धर्मोत्पत्तौ इत्यर्थः। धर्मोत्पत्तौ अङ्गं भवति, धर्मे इत्युक्ते धर्मोत्पत्तौ, तद् एकविषयः। अर्थात् एतस्य प्रयोजनं, व्याकरणस्य पूर्वोक्तप्रतिपाद्यस्य विषयस्य एकं प्रयोजनं नाम धर्मोत्पत्ति। अपरं प्रयोजनं किमस्ति, द्वितीयं प्रयोजनं किमस्ति, प्रत्ययः। प्रत्ययः नाम प्रत्यये, प्रत्यये इत्युक्ते अर्थावबोधे इत्यर्थः। प्रत्यये इत्युक्ते अर्थावबोधे इत्यर्थः। तर्हि द्वितीयं प्रयोजनम् अर्थावबोधे अपि अङ्गं भवति, अर्थावबोधे अपि अङ्गं भवति। अङ्गं नाम पुनरपि वदामि, उपायः भवति, सहायकं भवति इत्यर्थः। अङ्गम् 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 इति शब्दस्य अहं पूर्वम् उक्तवान्, सहायकम्, अङ्गम् इत्युक्ते सहायकम् इत्यर्थः, सहायकम्। तर्हि तर्हि ये विषयाः, अर्थात् ये पूर्वोक्तप्रतिपादिताः विषयाः, ये धर्मोत्पत्तौ अङ्गं भवति, अनन्तरं ये शब्द एव अर्थावबोधे सहायकं भवति, ते सर्वे इदानीं पश्यतु अत्र ये शब्दाः भवन्ति, कीदृश अपोद्धारपदार्थाः ये सन्ति, क्षम्यताम् अन्वाख्येयाः शब्दाः ये सन्ति, ये च प्रतिपादकाः शब्दाः सन्ति, पुनः ये अबोद्धारपदार्थाः सन्ति, ये सिद्धलक्षणाः पदार्थाः सन्ति, ये कार्यकारणभावेन सम्बन्धाः भवन्ति, ये योग्यभावसम्बन्धाः भवन्ति, अनन्तरं ये धर्मोत्पत्तौ अङ्गं भवति, ये प्रत्यये अर्थावबोधे सहायकं भवति, ते सर्वे विषयाः
किम् अस्मिन् शास्त्रे लिंगैः स्वशब्दैः उपवर्णिताः इति तत्र तदा ते इति ये शब्दाः ये अर्थाः ये संबंधाः यानि प्रयोजनानि ते सर्वे किं भवन्ति इति मरणाल् भवत्याः कदाचित् सम्पर्कः गतः इति मन्ये इदानीम् आगतम् अस्तु तत् सर्वं किं भवति तत् सर्वं ते सर्वे विषयाः लिङ्गैः लिङ्गैः नाम सूचकैः इत्यर्थः अर्थात् सूचकैः लिङ्गैः नाम सूचकैः इत्यर्थः सूचकैः लिङ्गानि लिङ्गं नाम सूचनम् अर्थात् पारिभाषिकशब्दैः इत्यर्थः अत्र पारिभाषिकशब्दाः व्याकरणे बहु भवन्ति खलु यदा भिन्नभिन्नप्रत्ययाः भिन्नभिन्नसंज्ञाः एतत् सर्वं वस्तुतः एतानि सर्वाणि सूचकानि सूचकानि इत्युक्ते लिङ्गानि एतानि सर्वाणि लिङ्गानि सूचकानि भवन्ति तदेव लिङ्गैः लिङ्गैः नाम सूचकैः सूचकैः नाम पारिभाषिकैः शब्दैः पारिभाषिकैः शब्दैः संज्ञाः तत्र सन्ति तत्र किं भवति भिन्नभिन्नसंज्ञाः भवन्ति भिन्नभिन्नप्रत्ययाः भवन्ति तत्सर्वं तैः पुनः अपरं किमस्ति अर्थात् तत्र तर्कः भवति तत्र ऊहः भवति तत्सर्वं भवति तत्र कुत्रचित् वयं जानीमः आचार्यस्य प्रयोगः प्रमाणं भवति ज्ञापकैः कुत्रचित् आचार्यस्य प्रयोगः यदा उदाहरणं नकारस्य द्वयोः नकारयोः प्रयोगं कृत्वा आचार्यः आदौ एव कन्फ्यूस् करोति आदौ एव आचार्यः पाणिनीयसूत्रे एव अस्मान् संशये स्थापयति अय्युण् इत्यपि करोति लण् इति करोति तदनन्तरं पुनः पृच्छति अण् इत्युक्ते कः नकारः प्रयोक्तव्यः भवति इति संशयः कारणम् अण् इति आ इ उ अण् अपि भवति अनन्तरं तत्र आ इ उ ऋ लृ ए ओ ऐ औ अण् अपि भवति तर्हि कः अण् प्रत्ययः स्वीकर्तव्यः स एव एका सूचना एकया दृष्ट्या आचार्यः सूचयति किं व्याख्यानतो विशेषप्रतिपत्तिः इति तत्र व्याख्यानतो विशेषप्रतिपत्तिः न हि सन्देहात् अलक्षणम् इति परिभाषा परिभाषाः सर्वे सामान्यतः परिभाषाः सूचकाः मध्ये मध्ये लिंक गच्छति तेन मम रेकॉर्डिंग वस्तुतः बहु डिस्टर्ब भवति अयि भवति एवं यदि मध्ये मध्ये गच्छति तत् रेकॉर्डिंग अपि स्थगितं भवति खलु अहं न स्थगयामि एवमेव तत् स्थगति भवति न स्थगयति तद् अहं जानामि परन्तु तेन किं भवति बहु डिस्टर्बेन्स भवति न कश्चन उपाय प्रतिदिनम् एवं भवति मध्ये अहम् अवगन्तुं शक्नोमि अस्तु तर्हि तर्हि किमुक्तं मया तर्हि ते सर्वे विषयाः लिङ्गैः इति तदेव अहम् उक्तवान् आचार्यस्य भिन्नभिन्नसूचनाभिः भिन्नभिन्नज्ञापकैः भिन्नभिन्नसंज्ञाभिः एवं सूचित लिङ्गैः सूचकैः एवम् अन्यं तु नाम किमस्ति तत्र सूत्ररूपेण स्वशब्दैः प्रतिपादितः स्वशब्दैः नाम सूचकैः नाम सूचनाद्वारा यदा परिभाषाः भवन्ति तादृश स्वशब्दैः नाम सूत्रद्वारा वार्तिकद्वारा भाष्यद्वारा इति पाणिन्यादिमुनयः ते किम् उक्तवन्तः सूत्रद्वारा स्वशब्दैः नाम तदस्ति सूत्रद्वारा वार्तिकद्वारा भाष्यद्वारा च अस्मिन् शास्त्रे नाम अस्मिन् व्याकरणशास्त्रे उपवर्णिताः इत्युक्ते वर्णितवन्तः इत्यर्थः प्रतिपादितवन्तः इत्यर्थः तदनन्तरं पुनः वदन्ति ते ये लिङ्गैः स्वशब्दैः अस्मिन् शास्त्रे उपवर्णिताः ते ये लिङ्गैः अनन्तरं स्वशब्दैः शास्त्रेस्मिन् उपवर्णिताः ते
किं कुर्वन्ति तेषां किं अस्ति स्मृत्यर्थं ते सर्वे स्मृत्यर्थं केचिदेव यथागमं अत्र अनुगम्यन्ते इति क्षम्यतां स्मृत्यर्थं अनुगम्यन्ते केचिदेव यथागमं राइट ते सर्वे स्मृत्यर्थं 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 इत्युक्ते कः अर्थः अनायासेन स्मरणार्थम् इत्यर्थः अर्थात् साधुशब्दानां विवरणम् अथवा एतत् सर्वं किं भवति स्मृत्यर्थं स्मृत्यर्थम् इत्युक्ते तत्र आशयः एषः अनायासेन अवगमनाय स्मृत्यर्थम् इति अर्थात् साधु असाधु शब्दानाम् अवगमनाय अनायासेन अवगमनाय स्मरणाय च केचिदेव केचिदेव इत्युक्ते केचित् अर्थात् किं साधवः एव केचिदेव अल्प अल्पेण लाघवेन यथागमं शास्त्रानुसारं यथागमं नाम शास्त्रानुसारं अत्र इत्युक्ते अस्मिन् वाक्यपदीये किं भवति अस्मिन् वाक्यपदीये अनुगम्यन्ते इत्युक्ते तत्र विव्रियन्ते इत्यर्थः प्रतिपाद्यन्ते विव्रियन्ते इत्यर्थः तर्हि इदानीम् एवम् एतस्य शास्त्रशरीरस्य अष्टावयवकरूपस्य शास्त्रशरीरस्य अष्टपदार्थीरूपं शास्त्रशरीरम् एवम् आचार्यः एभिः कारिकाभिः अत्र प्रतिपाद्यन्ते अर्थात् किं किम् अस्ति पुनरेकवारं स्मरणं कृत्वा वयम् अग्रे गच्छामः किं शब्दाः ये अन्वाख्येयाः ये च प्रतिपादकाः ये च अर्थाः अभूद्धारपदार्थाः स्थितलक्षणाः ये च सम्बन्धः कार्यकारणसम्बन्धः योग्यभावसम्बन्धः ये च प्रयोजनं यानि च प्रयोजनानि अथवा प्रयोजनद्वयं धर्मः धर्मोत्पत्तिः अर्थावबोधः धर्मोत्पत्तौ अर्थावबोधे च यत् प्रयोजकं भवति ते सर्वे अत्रानुसारम् अत्र अनुगम्यन्ते अस्मिन् शास्त्रे प्रतिपाद्यन्ते विव्रियन्ते इत्यर्थः एवं त्रिभिः कारिकाभिः अष्टपदार्थीरूपं शास्त्रशरीरम् आचार्यः अत्र प्रतिपादितवान् अत्र इत्युक्ते वाक्यपदीयग्रन्थे इति अर्थः अस्माभिः स्वीकरणीयः यथागमम् अत्र किं भवति स्मृत्यर्थम् अनुगम्यन्ते केचिदेव यदागमम् अत्र इति योजनीयम् तर्हि इदानीम् अन्यः अपि आगतः इदानीं वयम् एकवारं कारिकाः पठित्वा वयम् अग्रे गच्छामः अबोद्धारपदार्थाय योग्यभावेन च स्थिताः धर्मे च प्रत्यये चाङ्गम् संबंधा साधुषु लिंगैश्च स्वशब्दैश्च शास्त्रेऽस्मिन्नुपवर्णिताः एवम् अष्टपदार्थीरूपं प्रतिपाद्य अग्रे आचार्यः
एतत् पूर्ण विवरणं मया कृतं अग्रे आचार्यः एवं वदति तत्र एकः विषयः इदानीं अग्रिमकारिकायाः शब्दानां प्रयोगः किमर्थम् अर्थावबोधाय अर्थावबोधनमेव शब्दप्रयोगस्य प्रयोजनम् एतद् वयं स्पष्टं जानीमः एवमस्ति भवन्तः शास्त्रसम्मत शब्दः अपि अर्थं बोधयन्ति अर्थसाधु शब्दाः शास्त्र असम्मत शब्दाः इत्युक्ते असाधु शब्दाः ते अपि अर्थावबोधं कारयन्ति इत्युक्ते साधु शब्दादपि अर्थबोधः भवति असाधु शब्दः शब्दादपि तत्र शास्त्रबोधः अर्थबोधः भवति तर्हि पुनः भवन्तः किमर्थं साधु शब्दानामेव प्रयोगः करणीयः इति भवताम् एवं नियमः किमर्थम् साधु शब्दादपि अर्थबोधः भवति अर्थ असाधु शब्दादपि अर्थबोधः भवति चेत् साधु शब्दप्रयोगः एव करणीयः इति आवश्यकता नास्ति सा व्यवस्था निर्मूला अस्ति तस्याः व्यवस्थायाः आवश्यकता नास्ति कारणं भवन्तः जानन्ति अर्थावबोधनमेव शब्दस्य प्रयोजनं शब्दप्रयोगस्य प्रयोजनं नाम किमस्ति अर्थावबोधनम् अर्थावबोधनं तु साधु शब्दादपि भवति असाधु शब्दादपि भवति तर्हि पुनः साधु असाधु व्यवस्था किमर्थम् इति प्रश्नः तस्य प्रश्नस्य उत्तररूपेण अग्रिमकारिका तत्र किं वदति इति पश्यामः तत्र इदानीं कारिकाम् एकवारं पठामः कारिकां पठित्वा अग्रे गच्छामः शिष्टेभ्य आगमात् सिद्धाः विपरीतास्तु साधवः शिष्टेभ्य आगमात् सिद्धा साधवो धर्म साधनम् प्रत्यायनाभेदे अर्थप्रत्ययनभेदे नास्ति तत्र मुद्रणदोषः अर्थप्रत्यायनाभेदे इति अस्ति अर्थप्रत्यायनाभेदे विपरीतास्तु साधवः इति अस्ति तत्र पश्यामः शिष्टेभ्यः आगमात् सिद्धाः साधवः धर्मसाधनम् अर्थप्रत्यायनाभेदे विपरीताः तु असाधवः इति पदच्छेदः शिष्टेभ्यः आगमात् सिद्धाः साधवः धर्मसाधनम् अर्थप्रत्यायनाभेदे विपरीताः तु असाधवः इति अर्थप्रत्यायना अभेदे इति अस्ति अर्थप्रत्यायन अभेदे अर्थात् उभयोरपि असाधूनां च शब्दानाम् अर्थप्रत्यायक अर्थप्रत्ययन अभेदे अर्थात् अर्थावबोधनम् अपरकं नाम अर्थावबोधनम् अर्थावबोधन सामर्थ्यस्य अभेदः इत्युक्ते अभेदः नाम तुल्यता अस्ति इत्यर्थः साधु शब्दः अपि अर्थावबोधं कारयति असाधु शब्दः अपि
अर्थावबोधं कारयन्ति इति तयोः द्वयोः अर्थप्रत्यायने अर्थप्रत्यायने नाम अर्थावगमने अर्थावबोधने इत्यर्थः अर्थप्रत्यायनं नाम अर्थावबोधनम् इत्यर्थः अर्थावबोधने किं नास्ति भेदः नास्ति उभोपि अर्थबोधं जनयति अर्थबोधं जनयतः उभोपि तर्हि अर्थावबोधने अर्थप्रत्यायने साधूनां असाधूनां च किं भवति अभेदे अपि शिष्टेभ्यः आगमात् शिष्टेभ्यः लब्धात् इति एकशब्दस्य तत्र अध्याहारः करणीयः तत्र सः शब्दः नास्ति पूर्णार्थवबोधाय अन्वये वयम् एकस्य शब्दस्य ग्रहणं कुर्मः तत् किमस्ति लब्धात् इति इत्युक्ते शिष्टेभ्यः लब्धात् शिष्टाः के शिष्टाः नाम पूर्विकाः आचार्याः शिष्टाः नाम अस्मत्पूर्विकाः आचार्याः इन्द्र चन्द्र काशकृष्ण आपिशलि पाणिन्यादि सर्वे ते सर्वे शिष्टाः इन्द्रचन्द्रादि काशकृष्ण आपिशलि स्फोटायन इति पाणिनि पतञ्जलि पर्यन्तं ये सर्वे तत्र ये मुनयः ऋषयः ते सर्वे तेभ्यः तेभ्यः इति शिष्टेभ्यः तेभ्यः लब्धात् लब्धात् इति प्राप्तात् तेभ्यः आचार्येभ्यः प्राप्तात् आगमात् आगमात् नाम किमस्ति अत्र आगमो नाम व्याकरणशास्त्रम् इत्यर्थः अत्र आगमात् इत्युक्ते अस्मिन् प्रकरणे नाम व्याकरणशास्त्रम् अर्थात् शिष्टेभ्यः लब्धात् आगमात् व्याकरणशास्त्रात् व्याकरणात् किं भवति तत्र व्याकरणात् सिद्धाः सिद्धाः नाम के सिद्धाः शब्दाः शब्दाः इति अस्माभिः तत्र पुनरपि कंसे शब्दाः अन्वये पुनरपि एकः शब्दः योजनीयः भवन्तः अन्वयं लिखित्वा गच्छन्तु अर्थप्र वाक्यपदीयस्य अन्वयकरणं नाम अत्यन्तं कठिनं कार्यं बहवः शब्दाः अस्माभिः स्वीकर्तव्याः भवन्ति तर्हि अर्थप्रत्यायनाभेदे अपि अपि इति योजनीयम् शिष्टेभ्यः लब्धात् लब्धात् इति ब्राकेट् कारणं तत् नवीनं पदं तत्र नास्ति आगमात् सिद्धाः अर्थप्रत्यायकत्वं अर्थप्रत्यायकत्वे सङ्ग्ले अपि अभेदे अपि तथापि किं भवति शिष्टेभ्यः लब्धात् आगमात् सिद्धाः शब्दाः प्राप्ताः शब्दाः ते साधवः भवन्ति ते साधवः अतः धर्मसाधनं च भवति इत्यर्थः ते धर्मसाधनं साधवः सिद्धाः शब्दाः साधवः किं भवन्ति ते किं भवन्ति धर्मसाधनं भवति धर्मसाधनं भवति ते सिद्धाः शब्दाः साधुशब्दाः धर्मसाधनं नाम किं भवति धर्मसाधनं नाम अभ्युदयस्य मोक्षस्य च कारणं भवति इति धर्मः नाम अभ्युदयः मोक्षः च उभयमपि धर्मः भवति धर्मसाधनं भवति पुनः भवति इति नास्ति अस्माभिः योजनीयं धर्मसा तत्र किं भवति धर्मसाधनं च भवति साधवः भवन्ति ते अतः धर्मसाधनं च भवति विपरीताः विपरीताः शब्दाः विपरीताः इत्युक्ते विपरीताः शब्दाः इत्युक्ते असाधवः शब्दः विपरीतास्तु असाधवः एव ते वस्तुतः अधर्मसाधकाः भवन्ति ये साधुशब्दाः ते धर्मसाधनं भवन्ति ये अपशब्दाः ते एकया दृष्ट्या अनिष्टसाधनत्वेन असाधवः अथवा
अधर्म साधनं भवति इति भेदः अर्थावबोधने कोऽपि भेदः नास्ति अर्थात् किं भवति साधुशब्दः अपि अर्थावबोधनं कारयति असाधुशब्दः अपि अर्थावबोधनं कारयति भेदः कः शिष्टेभ्यः लब्धादागमात् साधुशब्दानां ज्ञानं भवति तेन साधुशब्दज्ञानेन धर्मसाधनं भवति अन्ये तु किं भवति अन्ये तु असाधवः भवन्ति तदर्थमेव महाभाष्ये एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके च कामधुग् भवति इति श्रुति अस्ति तदनन्तरं भवन्तः तत्र स्मरन्तु ते असुराः हेलय हेलय इति कुर्वन्तः प्राबभूवुः तस्मात् ब्राह्मणेन न म्लेच्छित वै न अपभाषित वै न म्लेच्छो हवा एष यतपशब्दः इति श्रुति तत्र पुनः एवं भिन्नभिन्न वाक्यानि तत्र कुत्र अस्ति महाभाष्ये अस्ति भिन्नभिन्न तत्र अस्ति शिष्टागमाः अपि सन्ति बाह्यागमाः अपि सन्ति एतस्मिन् विषये एतावद् उक्तं मया परन्तु किञ्चित् इतोपि अहं विवरणं करिष्यामि किञ्चित् अल्पकालं यावद् तद् वयम् अग्रिमवर्गे कुर्मः इति अहं पश्यामि एतद् इदानीं सामान्यतः एतस्य अन्वयार्थः मया प्रतिपादितः अर्थः नाम साधूनाम् असाधूनां च अर्थप्रत्ययेन भेदे सति किं भवति अपि शिष्टेभ्यः आगमात् सिद्धाः शब्दाः किं भवति साधवः भवन्ति ते धर्मसाधनं भवन्ति अन्ये तु असाधवः भवन्ति विपरीताः अन्य असाधवः भवन्ति ते अधर्मसाधनं भवन्ति इति एतयोः द्वयोः मध्ये भेदः इति अत्र व्यवस्था अस्मिन् विषये किञ्चित् विवरणं करिष्यामि यदा अस्माकं शुक्रवासरस्य वर्गे इदानीं वयम् अत्र समाप्तम्